अस्य श्री राम रक्षस्तोत्र मंत्रस्य पुद कौशिक ऋषि अनुष्टुप चंदः श्री सीता रामचंद्र देवता सीता शक्ति श्रीमाथ हनुमान के लकम श्री रामचंद्रे प्रीत्यर्थे ज्ञानं यायेद जानुवा रतशरदनुषो बद्ध पद्मासनस्त पीतं वा नवकमलदलस्वर्दिने प्रसन्नम् वामा करोडसीतमुखकमलमिलल्लोचनम् पदापम् नानालाङ्कारदीप्तम् ददतमुरुजटामण्डलम् रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तर यैकैकमक्षरं पुंसां महापातकलाशनं त्यात्वा नीलोद्वलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासितो न धनुर्पाणपाणिं नक्तञ्चरातकम् या जगत् प्रातु माविर्भूतमजम्य रामरक्षां पटे राज्ञां पापाखीं सर्वकामदां शिरो मे राघवं पातु पालं दशरथात्मजा कौशल्येय दृशौ पातु विश्वामित्र प्राणं पातु मकत्राता कं सौमित्रिवत्सरः चिह्वामित्यनिधि पातु कण्ठं वरत वन्दितः स्कन्दौ दिव्ययुधौ पातु भुजोपग्नेशकार करौ सीतापति पातु हृदयं जामदग्नजीत् मद्यं पातु करत्वं सी नाभिं जामवदाश्रयः सुग्रीवेशः कटिं पातु सक्तिनि हनुमत्प्रभू ऊरो रगोत्तमः पातु रक्षकुलविनाशक जानुनीषेतु तत्पातु जागे दशकातकः पादौ विभीषणश्रीदौ पातु रामो किलं वपुम् एतां रामबलोपेतां रक्षाम्यासु प्रतिपटेत् सचिरायुसुखी पुत्री विजयी विनये भवेत् पातालभूतलयोमा चारीणस्यमचारिणम् न द्रष्टुमपि शक्तस्ते रक्षिताम् रामनाभवी रामेति राम भद्रेति रामचन्द्रेति वा स्मरन् करोना लिप्यते पापये मुक्तिम् मुक्तिम् च जगच्चैत्रकमन्त्रेण रामनाभाक्षितम् यकण्ठे धारय तस्य करस्थः सर्वसिद्धयः वज्रपञ्जरनावेदं यो रामकवचं स्मरेत् ह्यात्मजं सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने तथा लिखितवान् तथा लिखितवान् प्राता प्रबुद्धो बुधकौशिका आदिष्टवान् यथा स्वप्ने रामरक्षण्यमामरः तथा लिखितवान् प्रातः प्रभुक्तो बुधकौशिकः आरामं कल्परक्षाणां विरामसकल्पादनाम् अविरामस्त्रिलोकानां रामः स्त्रीमन्सनं प्रभो सम्पन्नौ सुकुमारौ महाबलौण्डरेकपिशालाक्षौ चिरकृष्णजिनाम्बरौ पदमूलसिनौ दान्त तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्य प्रातरौ रामलक्ष्मणौ शरण्यो सर्वसत् धनुष्मताम् रक्षकुलनिहान्ताराम् त्रायेतां नुरगोतम् अथसज्जधनुषा विशुष्पशवक्ष याशुगनिशङ्गशङ्गिना रक्षणय मम रामलक्ष्मणाम गतपतिवची चापमानधरो युवा रामं स्मातु सलक्ष्मणो सन्मद्दः कवची कड्गी चापुबाणधरो युवा गच्छन् मनोरथस्माकं रामः पातु स लक्ष्मणः रामो दासरतिशूरो लक्ष्मणानुचरो बली काकुश्च पुरुषः पूर्णः कौशल्ये यो रगोत्तमा वेदान्तवेद्यो यज्ञेषः जानकी जानकीवल्लभा श्रीमान् प्रमेयपराय इत्येतानि जपन् मध्यक्तं श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सन्त्रानोऽपि न संशया रामं दूर्वदलश्यामं पद्माक्षं पीतवाशनं स्तुवन्ति नाम तीवेर्न ते संसारिणो नरः रामलक्ष्मण रघुवरं सीतपतिं सुन्दरम् தார்மிகம் ராஜேந்திரம் சத்யசந்தம் அகஸ்தம் கருணாவி தார்ம் ராஜேந்திர சத்தியம் தசரத்தனம் சம்தமூத்தி வந்தேலோக்கி ராவணாரியம் ராமயம रघुनाथाय नाताय सीतायः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम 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 श्रीराम राम शरणं भव राम राम न्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता राम राममत्सिका रामचन्द्रः स्वामी राम राममत्सकः रामचन्द्रः सर्वस्वं मे दयालो नान्यं जाने नैमा जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिरस्य तं वन्दे रघुनन्दनम् लोकाभिरामम् रणरङ्गधीरम् राजीवनेत्रम् रघुवंशनाथम् कारुण्यरूपम् करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवम् मारुततुल्यवेगम् चितेन्द्रियम् बुद्धिमतां वरिष्ठाम् वातात्मजं वानरयूतं मुख्यं श्रीरामदूतं शरणं पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकि कोकिलाम् आपदामहर्तारां दातारां सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो न तर्जनम् भव बीजार्जनम् सुखसम्पदाम् तर्जनम् यमदूतानां राम रामेति गर्जनम् रामो राजमणि सदा विजयते रामं रमेशं भजे रामेण विहतनि रामाय तस्मये नमः रामन्नास्ति परायणपरतरं रामस्य दासोऽस्महं रामे चित्तलयः सदा भवतो भो मामुद्धरा श्रीराम राम रमेति श्रीरामे मनोरमे सहस्रनाम तत्तुल्यं रामो नाम रानने श्रीराम राम रमेति रमे राम तुल्यं राम नाम वरानि श्रीराम राम रमेति रमे रामे मनोरमे तुल्यं रामनाम वरा विरचितं श्रीराम रक्षास्तोत्रम् सम्पूर्णम् श्रीराम जय राम जय जय राम श्रीराम जय राम Jay, Jay, Rama, Sri Rama Jay, Rama, Jay, Jay, Rama, Sri jaya Rama Jay, Rama, Jay, Jay, Rama, Jay, Rama, Jay, Rama, Jay, Rama,